उत्प्लावनम् एकः शास्त्रप्रयोगः। एषा द्रोणी, अस्यां जलं वर्तते। अधुना तस्याम् एकं पाषाणखण्डं स्थापयामि। तेन किं भवति? पाषाणखण्डस्य यावत् आयतनं तावत् जलम् उपरि आगच्छति। यदि वयं जलस्थितस्य पाषाणखण्डस्य भारं मापयामः तर्हि भारः न्यूनः दृश्यते। कियान् न्यूनः? यावत् जलम् उपरि आगच्छत् तत् पश्यत। तस्य जलस्य यावान् भारः तावान् एव भारः पाषाणखण्डस्य भारात् न्यूनः भवति। आयतनं तथा च भारः एतयोः भेदः वर्तते, तत् अवगन्तव्यम्। एषः भौतिकशास्त्रस्य पाठः। अग्रिमायां कक्षायाम् एतत् विस्तरेण पठिष्यामः।